श्री वाराही देवी स्तवम् ध्यानम् ऐंकारद्वयमध्य संस्थित लसद्भूबीजवर्णात्मिकाम् दुष्टारातिजनाक्षिवक्त्रकरपत्संभिनीं जृम्बिनीं लोकान्मोहयन्तीं दृशा च महासादंष्टाकरालाकृतिं वार्तालीं प्रणतोऽस्मि सन्ततमहं घोनिं रथोपस्थितां स्तवम् श्रीगिरिरथमध्यस्थां पोत्रिमुखीं चिद्घनैकसद्रूपां हलमुसलायुधहस्तां नौमि श्रीदण्डनायिकामम्बां वाग्भवभूवागीसी बीजत्रयठान्नवैश्यसंयुक्तां कवचास्त्रानलजाया यतरूपां नैमि शुद्धवाराहीं स्वप्नफलबोधयित्रीं स्वप्नेसीं सर्वदुःखविनिहन्त्रीं नतजनशुभकारिणीं श्रीगिरिवदनां नौमि सच्चिदानन्दां पञ्चदशवर्णविहितां पञ्चम्यम्बां सदाकृपालम्बां अञ्चितमणिमयभूषां चिन्ततिफलदां नमामि वाराहीं विज्ञापन्निर्मूलनविद्वेषीं सर्वदुःखविनिहन्त्रीं सकलजगत्सस्तम्भनचतुरां श्रीस्तम्भिनीं कलये दशवर्णरूपमनुवरविशदां तुरगाधिराजसंरूढां सुभदां दिव्यजगत्त्रयवासिनीं सुखदायिनीं सदा कलये उद्धत्रीक्ष्मां जलनिधिमग्नां दंष्ट्राग्रलग्नभूगोलां भक्तनतिमोदमानां उन्मत्ताकारभैरवीं वन्दे सप्तदशाक्षररूपां सप्तोद्धतिपीठमध्यगां दिव्यां भक्तातिनाशनिपुणां भवभयविध्वंसिनीं परां वन्दे नीलतुरघादिरूढां नीलाञ्चितवस्त्रभूषणोपेतां नीलाम्भां सर्वतिरस्करिणीं संभावये महामायां सलसंख्यमन्त्ररूपां विलसद्भूषां विचित्रवस्त्राढ्यां सुललिततन्वीं नीलाङ्कलये पशुवर्गमोहिनीं देवीं वैरिकृतसकलभीकरकृत्या विध्वंसिनीं करालास्यां शत्रुघ्नभीमरूपां ध्याये त्वां श्रीकिरातवाराहीं चत्वारिंशद्वर्णकमनुरूपां सूर्यकोटिसङ्काशां देवीं सिंहतुरङ्गा विविधायुधधारिणीं किटीं नौमि धूमाकारविकारां धूमानलसन्निभां सदा मत्तां परिपन्धियूधहन्त्रीं वन्दे नित्यं च धूम्रवाराहीं वर्णचतुर्विंशतिकामन्त्रेसीं समदमहिषपृष्ठस्थां उग्रां विनीलदेहां ध्याये गिरिवक्त्रदेवतां नित्यां बिन्दुगणतात्मकोनां गजदलावृत्तात्रयात्मिकां दिव्यां सदनत्रयसंशोभितचक्रस्थां नौमि सिद्धवाराहीं वाराही स्तोत्रमेतद्यः प्रपटेद्भक्तिसंयुतः सवे प्राप्नोति सततं सर्वसौख्यास्पदं पदम् इति श्रीवाराही देवी स्तवम्।